वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं। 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 वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं।
वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीम्। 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 वन्दे वाञ्छितमनोरथात्
चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम्
चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् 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 चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम्
शेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम्। वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां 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 कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम्। वन्दे वाञ्छितमनोरथात्
चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम्
चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम् वन्दे वाञ्छितमनोरथात् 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 चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम्
चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम् वन्दे वाञ्छितमनोरथात् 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 चन्द्रार्ककृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्वनीम्
कृतशेखरां कमलस्थितां चतुर्भुजा सिद्धिदात्री यशस्विनीम्